हरिः ओं श्रीगुरुभ्यो नमः श्रीमोकपञ्चशती पादारविन्दशतकम् न मस्यासंसज्जन्नमुचि परिबन्दी प्रणयिनी निसर्गप्रेङ्गोलत् कुरलकुलकालाहि शपले न गच्छा यद्दुक्तो तदिबयसि देवैतृमरुषां प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा न सज्जन् मुचि परिबन्दी प्रणयिनी निसर्गप्रेङ्गोलत् कुरलकुलकालाहि शपले न गच्छा यद्दुक्तो तदिभयसि देवैतृमरुषां प्रचारं कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुं महांतं महान्तं सन्तापं मदनपरिपन्दी प्रियतमे क्षणात्ते कामाक्षी त्रिपुवनपरीतापहरणे पडीयां संलप्स्ये पदकमलसेवामृतरसम् कदा दूरीकर्तुं कडुदुरितकाकोलजनितं महान्तं सन्तापं मदनपरिपन्दी प्रियतमे क्षणात्ते कामाक्षी त्रिपुवनपरीतापहरणे पडीयां संलप्स्ये पदकमलसेवामृतरसम् ययोः सान्त्यं रोचिः सततमरुणिं ययो ययोशान्त्रीकान्तिः परिपतति दृष्ट्वा नगरुचिं ययोः पागोत्रेकं पिपटिषदिभक्त्या किसलयं मृतिं न कामाक्ष्या मनसि चरणौ तनुमहे ययोः सान्त्यं रोचिः सततमरुणिं निस्पृहयते ययोशान्त्रीकान्तिः परिपतति दृष्ट्वा नगरुचिम् ययोः पागोत्रेकम् पिपटिषदि बत्या किसलयम् मृतिं न कामाक्ष्या मनसि चरणौ तौ ननुमहे जगन्नेतं नेतं। तम् परिमिति परित्यज्ञयतिभिः कुशाक्रीयस्वान्तैः कुशलदिशनैः शास्त्रशरणौ कवेश्यम् कामाक्षी ध्रुवमकृतकानाम् गिरिसुते गिरामैत्तम्बर्यम् तव चरणपद्मम् विजयते जगन्नेतम् नेतम् परिमिति परित्यज्ञयतिभिः कुशाक्रीयस्वान्तैः कुशलदिशनैः शास्त्रशरणौ कवेश्यं कामाक्षी ध्रुवमकृतकानां गिरिसुते गिरामैत्तम्बर्यं तव चरणपद्मं विजयते कृतस्नानं शास्त्रा मृतसरसिकामाक्षि नितरां तदानं वैशत्यं कलितरसमानन्दसुदय्या अलङ्कारं भूमेः मुनिजनमनशिन्मयमः भयोतेरन्दस्तं तव चरणरत्नं मृगयते कृतस्नानं शास्त्रा मृतसरसिकामाक्षि नितरां तदानं वैशत्यम् कलितरसमानन्दसुदया अलंकारं भूमेः मुनिजनमनशिन्मयमः भयोतेरन्दस्तम् तव चरणरत्नम् मृगयते मनोकेः मोहोत् भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्तां कामाक्षी प्रसुमरतमोवज्ञनजनः क्षणार्थं सान्नित्यं चरणमणिदीपो जननि ते मनोके हे मोहोत् भवतिमिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विदत्तां कामाक्षी प्रसुमरतमोवज्ञनजनः क्षणार्थं सान्नित्यं चरणमणिदीपो जननि ते कवीनां चेतोवन् नगरऋषिसम्पर्कि विभुत स्रवन्ति श्रोतावत् पडुमुगरितं हंसकरवैः दिनारम्भश्रीवन् नियतमरुणच्चायसुभकम् मदन्तः कामाक्ष्याः स्फुरतु पदपङ्गेरुहयुकम् कवीनां चेतोवन् नगरऋषिसम्पर्कि विभुत स्रवन्ति श्रोतावत् पडुमुगरितं हंसकरवैः दिनारम्भश्रीवन् नियतमरुणच्चायसुभकम् मदन्तः कामाक्ष्याः स्फुरतु पदपङ्गेरुहयुकम् सदा किम् सम्पर्कात् प्रकृतिकडिनैर्नाकमकुडैः तडैनीहारात्तेः

विभिन्ते सम्मोहम् शिशिरयति भक्तानपितृशाम् अदृश्यं कामाक्षी प्रकटयति ते पादयुकलम् पवित्राभ्यामम्ब प्रकृतिमृतुलाभ्यां तव शिवे पदाभ्याम् कामाक्षी प्रसपमपि भूतैः सचकितैः प्रवालैरम्भोजैः अपि च वनवासव्रततशाः सदैवाराभ्यन्ते परिचरति नाना पवित्राभ्यामम्ब प्रकृतिमृतुलाभ्यां तव शिवे पदाभ्यां कामाक्षी प्रसपमपि भूतैः सचकितैः प्रवालैरम्भोजैः अपि च वनवासव्रततशाः सदैवाराभ्यन्ते परिचरति नाना द्विजकनैः शिरादृश्याहंसैः कथमपि सदा हंस सुलभम् निरस्यन्दीजाट्यम् नियतजडमत्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनम् पयोजम् कामाक्ष्याः परिहसति पादाब्जयुगलीः शिरादृश्या कथमपि सदा हंस सुलभम् निरस्यन्दीजाट्यम् नियतजडमत्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनम् पयोजम् कामाक्ष्याः परिहसति पादाब्जयुगलीः सुरानामानन्द प्रफलनतया मण्डनतया न गेन्तु ज्योत्स्नापिः विसृमरदमःखण्डनतया भयोजश्रीद्वेषप्रदरतदया त्वच्चरणयोः विलासः कामाक्षी प्रगडयति नैषागरदशाम् सुरानामानन्द प्रबलनतया मण्डनतया न गेन्तु ज्योत्स्नापि भयोजश्रीद्वेष प्रदरतदया त्वच्चरणयोः विलासः प्रगडयति नैषागरदशाम् सितिं नगरजनुषां पादनलिन शवीनां शोणीम्ना तव लबन्ते नमने लभन्ते मन्दार कृतितनवबन्धुकुसुम स्रजां सामीशिन्यं सुरपुरपुरन्त्रीकचपराः सितिम्ना कान्तिनां नगरजनुषां पादनलिन शवीनां शोणीम्ना तव जननिकामाक्षि न मने लभन्ते मन्दार कृतितनवबन्धुकुसुम स्रजां सामी शिन्यं सुरपुरपुरन्त्रीकचपराः स्फुरन्मध्ये शुद्धे नगकिरणदुग्धाप्तिभयसां वहन्नब्जं चक्रे तरमपि च श्रितो श्रितोमात्स्यं रूपम् श्रियमपि तदा नो निरुपमां पतन नामा विजयते, पतनलिननामा विजयते स्फुरन्मध्ये शुद्धे नगकिरणदुग्धाप्तिभयसां वहन्नब्जं चक्रे तरमपि च श्रितो मात्स्यम् रूपम् श्रियमपि तदा नो निरुपमाम् तृतामाकामाक्ष्याः पतनलिननामा विजयते नगश्रीसन्नत्तस्तपकनिशितस्वैश्व किरणैः विशङ्गैः कामाक्षी प्रकटितलसत्पल्लवरुचिः सताम् कम्यः शङ्गे सकलफलताताः सुरतरुः त्वदीयः पादोऽयं दुहिनकिरिराजन्यतनये नगश्रीसन्नत्तस्तपकनिशितस्वैश्व किरणैः विशङ्गैः कामाक्षि प्रकटितलसत्पल्लवरुचिः सतां कम्यः शङ्गे सकलफलता सुरतरुः त्वदीयः पादोऽयं दुहिनकिरिराजन्यतनये वषत्कुर्वन्माञ्जी रजकलकलैः कर्मलहरी हवींषी प्रोदण्डं ज्वलितपरमज्ञानदहने महीयान् कामाक्षी स्फुटमहसि जोहोतिसुदियां मनोवेद्यां मातः तव चरणयज्वागिरिसुते वशत्कुर्वन्माञ्जी रजकलकलैः कर्मलहरी हवींषी प्रोदण्डं ज्वलितपरमज्ञानदहने महीयान् कामाक्षी स्फुटमहसि जोहोतिसुदियां मनोवेद्यां मातः तव चरणयज्वागिरिसुते महामन्त्रं किञ्चिन् मणिकटकनादैर्मृदु जपन् क्षिपन् दिक्षु स्वच्छं नगरुचिमयं बाष्मनरजः नतानां कामाक्षी प्रकृतिपडुरुच्चाट्यममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् महामन्त्रं किञ्चिन् जपन् क्षिपन् दिक्षु स्वच्छं नगरुचिमयं बास्मनरजः नतानां कामाक्षी प्रकृतिपडुरुच्चाट्यममता पिशाचीं पादोऽयं प्रकटयति ते मान्त्रिकदशाम् उदिते बोधयन्तौ तमसि निदरां जग्मुषि दशाम् कामाक्षी प्रकटमनुरागं विदधती सितेना चात्याङ्गम् नगरुचि पडेन्नाङ्क्रियुगली पुरन्त्री ते मातः स्वयमपि सरत्येव हृदयम् उदिते बोधेन्तौ तमसि निदरां जग्मुषि दशाम् कामाक्षी प्रकटमनुरागं विदतती। सितेना चात्याङ्गम् नगरुचि पडेन्नाङ्क्रियुगली पुरन्त्री ते मातः स्वयमपि सरत्येव हृदयम् दिनारम्भः सम्पन्नलिनविपिनानाम् अभिनवो विकासो वासन्तः सुगविपिगलोकस्य नियतः प्रदोषः प्रकटपरमज्ञानशशिनः चगास्तित्वत्पाद स्मरणमहिमाशैलतनये दिनारम्भः सम्पन्नलिनविपिनानाम् अभिनवो विकासो वा सुगविपिगलोकस्य नियतः प्रदोषः कामाक्षी चगास्तित्वत्पाद च गास्तित्वत्पाद दृदच्छायं नित्यं सरसिरुहमैत्रीपरिचितं नितानं दीप्तीनां बोधजनकम् मुमुक्षूनां मार्क प्रदनपडुकामाक्षि पदवीं पदं ते पादङ्गीं परिकलयते पर्वतसुते दृदच्छायं नित्यं सरसि परिचितं नितानं दीप्तीनां निखिलजगतां जगताम्बोधजनकम् मुमुक्षूनां मार्क प्रदनपडु कामाक्षि पदवीं पदं ते पादङ्गीं परिकलयते पर्वदसुते। सुते शनैस्तीर्त्वा मोहां पुदिमदसमारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौतवलभीं लभन्ते निःश्रेणीमिव झटितकामाक्षि चरणम् पुरश्चर्याभिस्ते पुरमदनसीमन्ति निजनाः शनैःस्तीर्त्वा मोहां पुदि मदसमारोढुमनसः क्रमात् कैवल्याख्यां सुकृतिसुलभां सौतवलभीं लभन्ते निःश्रेणीमिव जटित चरणं पुरश्चर्याभिस्ते पुरमदनसीमन्ति निजनाः